धम्मो शिवो भव। चतुरस्त्रमण्डलं कृतवान् तदुपनिवेद्यमात्रं गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षयेत्। सत्यं व्रतेन प्रगृह्णामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा।